तदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गति हेतवे विष्णुवादनि स्वरूपाणि लीलालोक विडम्बनम् कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथा सम्यक् नित्यसद्गति प्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकम् पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजो Oh.
स्वरूपाणि लीलालोक विडंबनम् कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथा सम्यक् नित्य सद्गति प्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या संपूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजाम् अनुग्रह्य सुप्रसन्न सुप्रह
Yeah.
प्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकम् पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्री सुब्रह्मण्यस्तोत्रं सम्पूर्णम्। आदित्य विष्णु विघ्नेश रुद्र ब्रह्म मरुर्गणाः लोकपाला सर्व देवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तं अचलं चरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गति हेतवे विष्णुवादनि स्वरूप विडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथा सम्यक् नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया भवदाराधनात्खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकम् पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो सम्पूर्णम्। फलमु ज्ञानप्राप्ति मोक्षप्राप्ति। विष्णु विघ्नेश रुद्र ब्रह्म मरुर्गणाः लोकपाला सर्व देवाश्चरा
चरम एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवम् अज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गति हेतवे विष्णुवादनि स्वरूपाणि लीलालोक विडम्बनम् दृष्ट्या संपूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजाम् अनुग्रह्य सुप्रसन्न द्विजोत्तमाः ते सर्वे
संपूर्णम्। फलमु ज्ञान प्राप्ति मोक्ष प्राप्ति। आदित्य विष्णु विघ्नेश रुद्र ब्रह्म मरुर्गणाः लोकपाला सर्व देवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशांतं अचलं चरम्। एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवम् अज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गति हेतवे विष्णुवादनि स्वरूप विडम्बनम् कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथा सम्यक् नित्यसद्गति प्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकम् पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो ते सर्वे मुक्तिमायन्ति।